ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 15 पाठः गतपाठः प्रवृत्तः। तस्मिन् 15 पाठे वयम् अट्कुवाङ्नुं यवायेपि इति सूत्रमादाय विचारं कृतवन्तः। तत्र अट्कुवाङ्नुं यवायेपि इत्यस्य सूत्रस्य कः अर्थः भवति इत्यत्र अस्माभिः चिन्तितं यत् प्रकृते अट्कुवाङ्नुभिः तत्र एककालावच्छेदेन अर्थात् एकस्मिन् एव समये कस्मिंश्चित् उदाहरणे रेफनकारयोः मध्ये व्यवधानं कृतं भवति, तदा एव णत्वं भवति इत्यपि नास्ति, असम्भवात्। अथवा एतेषु विद्यमानेन केनचन एकेन एव व्यवधानं कृतं भवति, तदा अपि रामेण इत्यादौ यत्र अनेकेन व्यवधानं कृतम् अस्ति तत्र णत्वं न स्यात्। तर्हि कश्चन तादृशः सिद्धान्तः प्रकृते अस्माभिः आविष्करणीयः, येन सर्वविधा अपि मर्यादा शब्दानुशासनस्य रक्षिता स्यात्। तर्हि तत्र निर्णीयते यत् अट्कुवाङ्नुभिः व्यस्तैः यथासम्भवं मिलितैः, नाम एतेषु केनचन एकेन वा व्यवधानं कृतं भवति अथवा मिलितैः एतैः वा व्यवधानं कृतं भवति, अग्रे पृष्ठे स्थितैः वा व्यवधानं यदि कृतं भवति तदा अपि नकारस्य णत्वं भवति इति अस्माभिः तत्र दृष्टम्। अत्र च णत्वनिषेधार्थं क्षुब्ध इति शब्दस्य क्षुब्धादिगणयः पाठः कृतः, सः पाठः अपि प्रमाणं भवति इति तत्र अस्माभिः प्रतिपादितं। ततश्च सूत्रार्थः दृष्टः। समानपदे इत्यनेन अखण्डपदमेव तत्र गृह्यते। समानपदे इति च रसाभ्यां नोणः समानपदे इति गतसूत्रात् यत्पदम् अनुवर्तते तस्य पदस्य च अत्र अर्थः अस्माभिः दृष्टः कृतः। तेन रामनाम इति खण्डपदे अथवा तत्र असमानपदे तु णत्वं न भवति सत्सु निमित्तेष्वपि। कुतः? एकं पदं न तत्तु द्वाभ्यां पदेन निर्मितं, द्वाभ्यां पदाभ्यां निर्मितेन एकं समस्तपदं भवति इति तत्र दृष्टम्। ततः परं तत्र नाम क्रमशः एकैकस्य उदाहरणमपि अस्माभिः दृष्टमेव। उदाहरणं नाम अटाव्यवधाने सति, कवर्गेण व्यवधाने सति, पवर्गेण च व्यवधाने सति एकमेकम् उदाहरणं दृष्टं। ततः रामान् इत्यत्रापि णत्वस्य प्राप्तिः जायमाना अस्ति इत्यपि किञ्चित् चर्चितं। विशेषेण तु पश्चात् चर्चयिष्यते, तस्य प्राप्तस्य णत्वस्य निवृत्तिरपि करिष्यते। ततः तत्र आङ्ः उदाहरणं पर्याणद्धम् इति दृष्टं। तत्र उपसर्गादसमासेऽपि इत्यत्र यदि आङ्ः अनुवर्तनं न स्यात् तर्हि उपसर्गादसमासे णोपदेशस्य इत्यनेन कथं वा तत्र णत्वं वक्तुं शक्येत आङ् व्यवधाने सत्यपि। अतः तत्र
आङा मध्ये व्यवधाने कृते अपि उपसर्गस्थान्निमित्तात् परतः नकारस्य णत्वं भवतु इति एतदर्थं प्रकृते आङ् इति पठनीयम्। इतः उपसर्गादसमासे विणोपदेशस्य इति सूत्रं प्रति आङः अनुवर्तनं गतं भवतु इति एतदर्थम् अत्र आङ् ग्रहणं कर्तव्यम् इति कश्चन विचारः दृष्टः। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्, ननु अडव्यवाये इत्येव अत्र णत्वं भविष्यति किम् आङ्ग्रहणेन इत्यत आह। नाम भोः आङ् यः वर्तते तस्य अनुबन्धसहितस्य ग्रहणं तु न भवति खलु, अनुबन्धविनिर्मुक्तस्य एव ग्रहणं भवति खलु। अर्थात् अनुबन्धस्य इतसंज्ञां विधाय ततः तस्य लोपादिकं च कृत्वा एवं तत्र आ इत्येव खलु अवशिष्यते। स च अटियन्तर्भवति। अट् प्रत्याहारे ह्रस्वेण अकारेण दीर्घस्यापि ग्रहणत्वात् अयम् आङपि तत्र अन्तर्भवत्येव खलु। अतः किमर्थम् आङ् ग्रहणं प्रकृते कर्तव्यं, व्यर्थं खलु। अतः उपसर्गादसमासे पिणोपदेशस्य इत्यत्र अट्कुवाङ्मं व्यवायेपि इत्यनेन इत्यतः अड्व्यवाये इत्यर्थस्य अड्व्यवायेपि इत्यर्थस्य ग्रहणात् ऋणत्वं विधीयताम्। किमर्थं प्रकृते आङ् ग्रहणं कर्तव्यम् इति चेत् आङ् ग्रहणं प्रकृते प्रतिपादयति, नाम तस्य समर्थनं करोति, तस्य अपेक्षा अस्ति इति कथयति। किं कथयति? किं कथयति तत्तु अग्रिमे पाठे भविष्यति। एतावान् विचारः अस्माकं गते पाठे प्रवृत्तः। अयं च गतः पाठः 15 पाठः आसीत्। इदानीं तावत् प्रकरणस्यास्य अजन्तपुल्लिङ्गप्रकरणस्यास्य 16 पाठः आरब्धः भवति। अस्तु, तर्हि अग्रे मूले यत् समाधानमुक्तं तत्र इङ्गितं करोति। व्याख्याता कथयति पदव्यवायेऽपि इति। मूले पश्यन्तु, पदव्यवाये अपि इति निषेधं बाधितुम् आङ्ग्रहणम् इति। तत्र अणत्वस्य निषेधोऽपि अग्रे वक्ष्यते। तस्मिन् निषेधे एव अन्यतमं सूत्रमेकं पदान्तस्य इति वयम् अचिरेण एव पठिष्यामः। नभः भूभू गमिगमि इत्यादिना सूत्रेण इत्यादि सूत्रात् तत्र न इति अनुवर्तते। अतः सः निषेधः तत्र आरब्धो भवति। तर्हि पदव्यवायेऽपि इत्यपि कश्चन निषेधो वर्तते। कोऽर्थः? निमित्तनैमित्तिकयोर्मध्ये यदि केनचन पदेन व्यवधानं कृतं भवति तर्हि निमित्तात् परतः विद्यमानस्य नैमित्तिकस्य णत्वं न भवति इति तेन उच्यते। निमित्तं किं भवति? निमित्तानि कति सन्ति? 3: रेफः, षकारः, ऋकारश्च इत्युक्तमेव। एवं किल? नैमित्तिकं तु सर्वदा णत्वाय एकमेव भवति। किं? नकारः। समीचीनम्। अतः प्रकृते पर्याणद्धम् इति उदाहरणं पश्यन्तु। 3 पदानि इत्युक्तं खलु। त्रयाणां पदानां सङ्घातः अयं वर्तते। खण्डपदम् अस्ति इदं, न तु अखण्डपदम्। अतः परि आ नद्ध इत्यत्र मध्ये आ इत्यनेन व्यवधानं कृतं वर्तते। अतः एतादृशपदस्य व्यवाये अपि, नाम व्यवधाने अपि णत्वं न भवतु इति उच्यते पदव्यवायेऽपि इत्यनेन सूत्रेण। समीचीनम्। माषकुम्भवापेन इत्यादीनि तत्र उदाहरणानि उच्यन्ते।
माषकुम्भवापेन। तत्र कुम्भ इति पदेन मध्ये व्यवधानं कृतं भवति। एवं खलु। माष इत्यत्र निमित्तं वर्तते षकारः, नैमित्तिकः वर्तते वापेन इत्यत्र नकारः। तत्र मध्ये माष इति कुम्भ इति पदेन व्यवधानं कृतं भवति इति कृत्वा नकारस्य णत्वं न भवति। एवं खलु। तत्र यद्यपि सूत्रस्यास्य अग्रे समासेषु पठनं करिष्यते, तत्र उदाहरणानि अस्य लप्स्यन्ते, परन्तु प्रकृते प्रकृतप्रसङ्गं गृहीतुं तत्र सामान्येन इमानि द्वित्राणि उदाहरणानि तत्र अस्माभिः अवगन्तव्यानि। एकं पर्याप्तं, पदव्य माषकुम्भवापेन इति। यदि अयं निषेधः न स्यात् तर्हि इतः पूर्वम् असमानपदेष्वपि णत्वविधानं यदुक्तं वर्तते अष्टाध्याय्यां तस्य सम्प्राप्तिः स्यात्। पश्यन्तु, णत्वविधानं समानपदे अपि अस्ति, असमानपदे अपि अस्ति, अर्थात् अखण्डपदे अपि वर्तते। परन्तु अखण्डपदे णत्वविधानम् अग्रे अस्माभिः पठिष्यते विस्तरेण। परन्तु खण्डपदेष्वपि नाम समस्तपदेष्वपि यदि केनचन पदेन मध्ये व्यवधानं कृतं भवति निमित्तनैमित्तिकयोर्मध्ये, तर्हि तत्र अपि षत्वं णत्वं न भवतु इति पदव्यवायेपि इत्यनेन उच्यते। परन्तु पदव्यवायेपि इति अयं यः निषेधः, सः निषेधः पर्याणद्धम् इत्यत्र न प्रवर्तताम्। तदर्थम् अट्कुवाङ्नुं व्यवायेपि इत्यत्र आङ्ग्रहणं क्रियते। तदाङ्ग्रहणसामर्थ्यात् उपसर्गादसमासे पिणोपदेशस्य इत्यनेन सूत्रेण मध्ये आङ्व्यवधाने सत्यपि नद्ध इत्यस्य नकारस्य णत्वं भवति, पर्याणद्धम् इति रूपं सिद्धं भवति। सम्यक् इति आङ्ग्रहणम् अत्र समर्थ्यते। सम्यक् इति मूले अपि अयं विचारः प्रवृत्तः एव। तदेव अस्य विचारस्य अवगमनाय एतेषु द्वित्रेषु सूत्रेषु किञ्चित् सूक्ष्मेक्षिकया अवधानं कर्तव्यम्। अष्टाध्याय्यां तानि सूत्राणि पूर्वमेव पृथक्कृत्य अथवा तेषां कौमुद्यां वा काशिकायां वा अन्यत्र वा अथवा यत्र कुत्रापि सरलतया अर्थः अवगन्तुं शक्यते। आदौ एव अर्थः बुद्धौ स्थापनीयः। पदव्यवायेपि उपसर्गादसमासे पिणोपदेशस्य इति प्रकृते यद्वयं पठन्तः स्मः तत्तु अस्ति एव। एवं खलु। ततः अग्रे कश्चन विशिष्टः विचारः अत्र उच्यमानः वर्तते। एतावता आङ्ग्रहणस्य किं प्रयोजनम् इति दर्शितवान् ग्रन्थकारः। अट्कुवाङ् नुम्, आङ्गः परतः कः वर्तते? नुम्। नुम् ग्रहणं सूत्रे कर्तव्यं वा न वा इति कश्चन विशिष्टः विचारः अधुना अग्रे भवति आरब्धः। तत्र कथयति, अवतरणिकां बध्नाति। किं कथयति पश्यन्तु। ननु इवि प्रीणने कश्चन धातुः, प्रीणनार्थे इवि इति इदित् धातुः सः। ल्युट् नाम तस्मात् ल्युट् प्रत्ययः भवति। कस्मिन् अर्थे भवति? कृदन्तेषु ज्ञास्यते। का स्थितिः? इवि यु। अग्रे कथयति अनादेशः। केन? युवोरनाकौ इत्यनेन सूत्रेण अस्य यु इत्यस्य स्थाने अनादेशो भवति। इवि अना इति। अग्रे कथयति इदित्वान् नुम्
सूत्रमेकं तिङन्तेषु पठिष्यते अस्माभिः इदितो नुम् धातोः इति। तेन सूत्रेण प्रकृते धातोः नुमागमः भवति। इति इत्यत्र यः इकारः अस्ति खलु सः इतसंज्ञकः। उपदेशे जननासिक इत्यनेन तस्य इतसंज्ञा भवति, तस्य लोपः इत्यनेन च लोपः भवति। इव इति अवशिष्यते। परन्तु इदित्करणस्य प्रयोजनं किम्? इदितो नुम् धातोः, तेन नुमागमः भवति। नुमः न इति अवशिष्यते। एवं खलु। स च मित्। मित् यदि तर्हि मिदजोन्त्यात् परः इत्यनेन सूत्रेण अत्र इकारात् परतः वकारात् च पूर्वम् आगत्य नुम् तिष्ठति। का स्थितिः जायते? इन्व अन, इन्वन इति जायते। समीचीनम्। इन्वन इति। तर्हि तत्र एकारः क्षन्तव्यः, प्र इति उपसर्गः योज्यते। प्रे इन्वन गुणसन्धिः भवति आदुगुणः इत्यनेन। प्रेन्वन इति। ततः सुप्रत्ययः, तस्य अमादेशः प्रेन्वन अम् पूर्वरूपं भवति। प्रेन्वनम् इति रूपम् अत्र सिद्ध्यति। सम्यक् कथयति अग्रे। अत्र कुमति च इति नुमा व्यवधाने अपि णत्वं स्यात् इति। एवं खलु। कुमति च इति एकं सूत्रं, परन्तु तेन सूत्रेण अत्र णत्वं भवति वा इति मम काचित् विप्रतिपत्तिः वर्तते। एवं खलु। कुतः इति चेत् तां विप्रतिपत्तिमहं भवतां पुरतः उपस्थापयितुं कामः। तदर्थम् एकवारम् अस्माभिः प्रकृते सूत्रार्थः अवश्यं द्रष्टव्यः। कुमति च इत्यस्य सूत्रार्थः भवति एवम्। कवर्गवती च उत्तरपदे परतः। एवं खलु। नाम अत्र उत्तरपदं परतः कीदृशमपेक्षितं? यत् कवर्गवत् भवेत्। एवं खलु। नाम तस्मिन् कवर्गस्थः कश्चन वर्णः भवेत्। एवं खलु। इन्वन, इन्वन इत्यत्र तु कवर्गस्थः कोऽपि वर्णः नास्ति। अस्तु, अन्यत् पश्यामः किं कथयति तत् सूत्रं। प्रातिपदिकान्तनुम् विभक्तिषु पूर्वपदस्थान्निमित्तात् उत्तरस्य नकारस्य णकारादेशो भवति इत्युच्यते। नाम प्रातिपदिके विद्यमानः यः नकारः अथवा नुमि विद्यमानः यः नकारः अथवा विभक्तौ विद्यमानः यः नकारः, तस्य नकारस्य णत्वं भवति उत्तरपदे विद्यमानस्य। परन्तु यदि तद् उत्तरपदत्वेन यत् स्वीकृतं वर्तते तस्य सः तद् उत्तरपदं कवर्गवत् स्यात्। एवं खलु। कु, कुमति च, कु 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 अस्य अस्ति इति कुमत्, तस्मिन् कुमति, तस्मिन् कुमति परतः सप्तमी विभक्तिः अस्ति, तस्मिन् इति निर्दिष्ट इत्यादि परिभाषा तत्र उपतिष्ठते। एवं खलु। परन्तु प्रकृते इन्वन इति उत्तरपदं यद् वर्तते तत्तु भोः कुमन्नास्ति खलु। अर्थात् तस्मिन् कवर्गस्थः वर्णः नास्ति एव खलु। अतः तस्मिन् विद्यमानस्य नुमः कुमति च इत्यनेन कथं वा णत्वं भवितुम् अर्हति इति मम विप्रतिपत्तिः अत्र वर्तते। अतः अत्र कुमति च इति वक्तव्यस्यापेक्षया प्रातिपदिकान्तनुम् विभक्तिषु इति यदि उच्येत तर्हि कथं स्यात् वा न वा? तदर्थं तदेव प्रातिपदिकान्तनुम् विभक्तिषु इत्यस्य अर्थः अपि किञ्चित् अस्माभिः द्रष्टव्यः वर्तते। किमुच्यते?
प्रातिपदिकान्ते नुमि विभक्तौ च यः नकारः तस्य पूर्वपदस्थान्निमित्तात् उत्तरस्य वाणकारादेशः भवति इति। नाम विकल्पेन वा अत्र णत्वप्राप्तिः दर्शनीया इति। एवं किल। परन्तु तेन णत्वप्राप्तिः दर्शयितुं शक्यते। परन्तु कुमति च इत्यनेन तु प्रकृते णत्वप्राप्तिः न मे बुध्यते। कुतः? यतः कवर्गवत् पदं परतः नास्ति, इन्वन इति। अस्तु, भवतु। अस्मिन् विषये भवतां संशयस्य दृढतया उत्पत्तिः अथवा तस्य संशयस्य निवृत्तिः तावता न भवितुं शक्यते यावता भवन्तः प्रातिपदिकान्तनं विभक्तिषु इति कुमति च इति सूत्रं च सम्यक्तया सूक्ष्मेक्षिकया न पश्येयुः। भवतु नाम प्रकृते भवन्तः प्र इन्वन इत्यत्र णत्वं प्राप्तं भवति इति भवन्तः चिन्तयन्तु। कुमति च इत्यनेन वा प्रातिपदिकान्तनं विभक्तिषु इत्यनेन वा। यतः प्रातिपदिकान्तनं विभक्तिषु इत्यस्य अनुवर्तनं कुमति च इत्यत्रापि वर्तते। समीचीनम्। कुमति च इत्यनेन भवति इति तु मया नावगम्यते, परन्तु प्रातिपदिकान्तनं विभक्तिषु इत्यनेन वैकल्पिकं णत्वं भवितुमर्हति इति तु किञ्चित् किञ्चित् अवगम्यमानं वर्तते। अथवा व्याख्यातुः कुमति च इत्यनेन प्रकृते नुमः लेखने किं स्वारस्यम् इति तु चिन्तनीयम्। अस्तु, सद्यः तेन प्रकृते णत्वम् अतः प्राप्यमाणं वर्तते यतोहि प्रकृते उत्तरपदे विद्यमानः यः नकारः वर्तते सः नुमः सकाशात् लब्धः वर्तते, इन्वन इति। एवं खलु। एकः नकारः तु अत्र ल्युटः नकारः अस्ति, तस्य विषये न उच्यते। अपरः नकारः यः इदितो नुं धातोः इत्यनेन नुमः सकाशात् लब्धः वर्तते, तस्य विषये अत्र विचारः क्रियमाणः वर्तते। समीचीनम्। अतः किमुच्यते? नुमा व्यवधाने अपि णत्वं स्यात् इति एकं वर्तते। कुमति च इति नुमा व्यवधाने अपि णत्वं स्यात्। नैव सत्यं। नुमः एवम् इन्वन इत्यत्र नुमः अपि नकारः अस्ति खलु। ल्युटः सकाशात् लब्धः अपि नकारः अस्ति। प्रातिपदिकान्तनुं विभक्तिषु इत्यनेन किमुच्यते? नाम प्रातिपदिकस्थः यः नकारः, प्रातिपदिकस्य अन्ते विद्यमानः यः नकारः, एवं खलु। प्रातिपदिकान्ते नुमि विभक्तौ च यः नकारः, प्रातिपदिकस्य अन्ते यः नुं वर्तते तस्य, क्षन्तव्यः, प्रातिपदिकस्य अन्ते यः नकारः तस्य, एवं खलु। अपि च तत्र नुमि यः नकारः तस्य, विभक्तौ च यः नकारः तस्य, एवं खलु। प्रातिपदिकान्तस्य उदाहरणं तत्र माषवापिणौ इति दीयते। माषवापिन् इति शब्दः भवति, अथ नकारस्य णत्वं भवति। अस्तु, अवगम्यते। नुमि इत्यस्य उदाहरणं तत्र व्रीहिवापाणि इति दीयते। अस्तु, अवगम्यते। विभक्तौ णत्वस्य उदाहरणं दीयते माषवापेण इति। व्रीहिवापाणि इत्यत्र पश्यन्ति किल भवन्तः, व्रीहिवापानि इति तत्र नपुंसकलिङ्गे नकारः यः श्रूयते सः
नुमागमः वर्तते, तद् वयम् अजन्तनपुंसकलिङ्गप्रकरणे ज्ञास्यामः। ज्ञानानीतिरूपसाधनवेलायां नुमा एव सः नकारः लभ्यते। समीचीनं। प्रकृते पश्यन्तु, प्रेन्वन इत्यत्र प्रेन्वन इति खलु वर्तते। तत्र प्रातिपदिकस्य अन्ते नास्ति नकारः। प्रातिपदिकस्य अन्ते कः वर्तते? प्रातिपदिकस्य अन्ते तु अकारः अस्ति। ल्युडादेशं विधाय यथा आना इति आदेशः कृतः वर्तते, एवं खलु। नुमि नकारः अस्ति इति दृश्यते। विभक्तौ च यः नकारः, अत्र विभक्तौ नकारप्रसङ्गः तु प्रकृते नास्ति। समीचीनम्। एतत् सर्वमपि भवद्भिः तत्र नाम अस्माकं प्रातिपदिकान्तनुं विभक्तिषु इत्यस्य सूत्रार्थं पुरतः आदाय अत्र विचारः कर्तव्यः वर्तते। तर्हि व्याख्याता किं कथयन्नस्ति पश्यन्तु। नुमा व्यवधानेऽपि णत्वं स्यात्, परन्तु भोः, नाम एतत् कुतः एषः वदन्नस्ति? भवद्भिः गृहीतं किल? नाम अट्कुवाङ्नुं व्यवायेऽपि इत्यत्र यदि नुं ग्रहणं क्रियेत तस्य प्रकृते अनुवर्तनं स्यात्। क्व? तस्य अनुवर्तनं तु सर्वत्र अस्ति एव णत्वप्रकरणे। नाम प्रातिपदिकान्तनुं विभक्तिषु अथवा कुमति च इत्यत्रापि तस्य अनुवर्तनं स्यात्। तेन ततः नुमः अपि अनुवर्तनं स्यात्, अर्थात् नुं व्यवायेऽपि णत्वं स्यात् इति अर्थः खलु लभ्येत। तथा अर्थश्चेत् तर्हि प्रकृते प्र इत्यत्र पूर्वपदे विद्यमानात् रेफात् परतः विद्यमानस्य नकारस्य णत्वं स्यात्। कदा? नुमः व्यवाये अपि इति खलु वदन्नस्ति एषः। तर्हि प्रेन्वन इत्यत्र इन्वन इत्यत्र यः नुं कृतः वर्तते तेन व्यवधाने सत्यपि प्रेन्वन इत्यत्र नकारस्य यः अन्ते उपान्त्यः यः नकारः वर्तते, उपधाभूतः अस्मिन् प्रातिपदिके, तस्य नकारस्य णत्वं स्यात् इति शङ्कते एषः व्याख्याता। परन्तु तस्य णत्वं न प्राप्नोति। कुमति च इत्यपि पश्यतु, इत्यपि चिन्तयन्तु एकवारं। तेनापि अत्र णत्वं न प्राप्तं भवति। कथं? न तु प्रातिपदिकान्ते विद्यमानः नकारः वर्तते, नुमि व्यवधाने सति इति भवन्तः अवश्यं बुद्धिं कुर्वन्तु। एवं किल? एषः नकारः यः वर्तते प्रेन्वन इति शब्दे उपधाभूतः यः नकारः वर्तते सः न तु प्रातिपदिकस्य अन्ते वर्तते, न च नुमः सकाशात् लब्धः वर्तते, न च विभक्तिस्थः वर्तते। यथा टा स्थाने इनादेशं कुर्मः खलु, टा इति विभक्तिः भवति, तस्य स्थाने इनादेशं यदि कुर्मः तर्हि अयं नकारः विभक्तिस्थः इति कथयामः। परन्तु तादृशं तु अत्र किमपि नास्ति एव। तर्हि कथं वा कुमति च इत्यनेन णत्वं शङ्कते व्याख्याता इति चिन्त्यम्। अथवा अस्माकमेव अवगमने काचिन्न्यूनता स्यात्। सम्यक् यदि नुं ग्रहणं स्यात् तदा एताम् आपत्तिं प्रकटयन् अस्ति व्याख्याता। एवं खलु इति एकं कथयति। अपरं च नाम तदेव मम स्वयमेव संशयास्पदत्वं भजते एषा पङ्क्तिः। भवन्तः यदि व्याख्यातारः सुधीयः अस्याः पङ्क्तेः समन्वयनं कृत्वा मां वदन्ति, बोधयन्ति च, तर्हि नितान्तम् अहं तद् मम लाभाय चिन्तयेयं, विषयावगमनलाभाय चिन्तयेयम्। अस्तु, अग्रे नाम नुं ग्रहणे विप्रतिपत्तिं प्रकटयन् अस्ति। काश्चन विप्रतिपत्तिः कथयन् अस्ति। तत्र एका विप्रतिपत्तिः एषा, परन्तु णत्वस्य तत्र नुमा व्यवधाने सति
कुमति च वा प्रातिपदिकान्तरविभक्तिषु वा इत्यनेन णत्वस्य अहं प्राप्तिं नात्र अवगच्छन् अस्मि। अपि च आम्, नुम् यः वर्तते तस्य णत्वं कदाचित् स्यात् वा न वा? इन्वन् इत्यत्र नकार नुमः सकाशात् लब्धः नकारोऽपि वर्तते खलु, तस्यापि णत्वं स्यात्। तदेकं वक्तुं शक्यते। नाम नुमः, परन्तु तदर्थं नुमाव्यवधानं कर्तव्यमिति नास्ति खलु। तदर्थं नुम् ग्रहणस्य प्रयोजने तत्र विशिष्टं नाम प्रकृते नुमापि व्यवधानं स्यात् इति विप्रतिपत्तिस्थलमेव नुम् विषयम् आदाय अथवा नुमम् आदाय उत्पन्नं न भवति। कुतः? नुमा व्यवधाने सति काः काः विप्रतिपत्तयः, काः काः अनिष्टताः भवितुम् अर्हन्ति अथवा अपेक्षितानि रूपाणि लभ्यन्ते वा न वा इति विचारः क्रियमाणः अस्ति अत्र। अस्तु, एकं विचारम् इदानीं पार्श्वे स्थापयामः, अग्रे आगच्छामः। एकां विप्रतिपत्तिं पार्श्वे स्थापयामः, अग्रे आगच्छामः। किं कथयति? किञ्च बृहि वृद्धौ ल्युट् इदित्वान्नुम् एकः धातुः वर्तते बृहि, तत्र ल्युड् विधीयते एवं खलु। बृहि ल्युट् इदित्वान्नुं, तदेव इदितोनुं धातोः बृहि इति धातोः किम् अवशिष्यते? बृहु इति अवशिष्यते एवं खलु। धातुः सः इदिति कृत्वा नुं भवति। अतः बृह् इत्यत्र ऋवर्णः यः वर्तते तस्मात् परतः आगत्य नुं तिष्ठति। अतः बृ-न-ह इति आयाति। ततः ल्युट् इत्यस्य अनादेशः, नाम यु इत्यस्य युवोरणाको इत्यनेन अनादेशः का स्थितिः जायते? बृ-न-ह अन। अग्रे कथयति व्याख्याता, नश्चावदान्तस्य झलि इति अनुस्वारः। अनेन अनुस्वारः भवति। किं रूपं सिद्ध्यति? बृंहणम् इति। सम्यक्। इति एकं रूपम्, अस्य रूपस्य सिद्धिं बुद्धौ स्थापयामः। अग्रे कथयति, तृंहू हिंसायाम् ऊदितधातुः वर्तते ल्युट् एवं खलु। का स्थितिः जायते? तृंह यु अनादेशः, तृंह अन। कथयति, स्वाभाविकोऽयम् अनुस्वारः तृंहणम् इति। नाम तृंहणं, यत्र तृंहु इति वर्तते तत्र अनुस्वारः यः लब्धः वर्तते सः स्वाभाविकः वर्तते एवं किल। तत्र नुमः सकाशात् लब्धः अस्ति अयम् अनुस्वारः इति नास्ति। बृंहणम् इत्यत्र तु नुमः सकाशात् लब्धः वर्तते अनुस्वारः इति अङ्गीकुर्मः एवं खलु। परन्तु बृंहणम् इत्यत्र एवं खलु। परन्तु तृंहणम् इत्यत्र तु नुमः सकाशात् न लब्धः वर्तते। कः? अनुस्वारः। तत्र कथयति, इह उभयत्रापि णत्वं न स्यात् एवं खलु। नाम तृंहणं बृंहणम् इति उभयत्रापि णत्वं न स्यात्। कुतः? कथयति, अनुस्वारस्य अडाद्यनन्तर्भावात् इति। नाम यः अनुस्वारः वर्तते सः अडादिषु नान्तर्भवति खलु, वा न वा? नुमः तत्र तृंहणम् इत्यत्र नुमः नैव, बृंहणम् इत्यत्र नुमः सकाशात् लब्धः यः अनुस्वारः सः अडादिषु नान्तर्भवति। बृंहणम् इत्यत्र स्वाभाव्येन एव यः वर्तते अनुस्वारः सः अडादिषु नान्तर्भवति। अतः प्रकृते णत्वं न स्यात् इत्यत आह। किमाह? नुं ग्रहणमिति। नाम एतावता नुं ग्रहणमिति इति पङ्क्तिं पठिष्यामः, परन्तु एतावता विप्रतिपत्तिद्वयं प्रकटितवान् व्याख्याता नाम अवतरणिकायां।
नाम प्रेन्वनम् इत्यादिषु णत्वं स्यात्, परन्तु तत्र णत्वप्राप्तिः मया तु नावगता, भवन्तः कदाचित् अवगतवन्तः स्युः, भवतु नाम। आम्, अत्र अङ्गीकुर्मः। बृंहणं दृंहणम् इत्यत्र अनुस्वारः अट्कुवाङ्मम् इत्यादिषु न पठितः, एवं खलु। अतः कृत्वा प्रकृते णत्वं प्राप्तं न भवति। इत्यत आह किमाह नुं ग्रहणमिति मूले पश्यन्तु। नुं ग्रहणम् अनुस्वारोपलक्षणार्थम् इति कथयति। नुं ग्रहणेन अनुस्वारो लक्ष्यते। आदौ तत्र उच्यते, नाम नुं ग्रहणस्य प्रयोजनं सामान्येन उच्यते, यद्यपि इदं प्रयोजनं नास्ति, अस्य तु प्रत्याख्यानमेव अचिरेण क्रियमाणं वर्तते। नाम नुं ग्रहणं किमर्थं कृतं भोः, तद् नुं ग्रहणम् अनुस्वारोपलक्षणार्थम् अस्ति। अनुलक्षणार्थं नाम उपलक्षणार्थं नाम कथयति व्याख्याता अग्रे, नुं ग्रहणेन अनुस्वारो लक्ष्यते इति। नुं ग्रहणेन प्रकृते अनुस्वारः अस्माभिः ज्ञेयः, अनुस्वारः अत्र लक्ष्यते, एवं खलु। यतः भवद्भिः बृंहणम् इत्यत्र दृष्टं, तत्र नुम् इति अस्ति, तस्य नुमः यः नकारः, तस्य नकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः कृतः। परन्तु तृंहु हिंसायाम् इत्यत्र तु नुमः सकाशात् न लब्धः वर्तते खलु अनुस्वारः। अतः तत्र अनुस्वारेण व्यवधाने सति कथं णत्वं स्यात्, एवं खलु। अतः नुं ग्रहणेनापि, यदि नुं ग्रहणेन अनुस्वारः एव ग्राह्यः, तर्हि सा सङ्गतिः तु तत्र कर्तुं शक्या यत्र नुमः सकाशात् अनुस्वारः लब्धः वर्तते बृंहणम् इत्यादिषु, यत्र तु स्वाभाव्येन एव अनुस्वारः वर्तते धातोः मूलावस्थायामेव तृंहणम् इत्यत्र। तर्हि तत्र कथं णत्वं स्यात् अनुस्वारेण व्यवधाने सति। निमित्तं किं भवति तत्र ऋकारः, नैमित्तिकस्तु नकारः एव, ल्युटि स्थितः नकारः एव, एवं खलु। ततः अग्रे कथयति प्रयोगानुसारादित्यर्थः। नाम प्रयोगानुसारेण प्रकृते नुं ग्रहणेन अनुस्वारः लक्ष्यते, नाम नुं ग्रहणम् अनुस्वारोपलक्षणार्थम् इति उक्तं खलु। नुम अनुस्वारः ज्ञातव्यः अत्र, अतः तादृश नुमः सकाशात् लब्धेन अनुस्वारेण यत्र व्यवधानं कृतं भवति, तादृशस्य व्यवधाने सत्यपि नकारस्य णत्वार्थं नुं ग्रहणं कर्तव्यमित्युच्यते, एवं खलु। कथयति अग्रे, एवञ्च नुं ग्रहणं प्रत्याख्येयम्। किमर्थं प्रत्याख्येयं? यतोहि तेन सर्वत्र मर्यादा न खलु जायमाना अस्ति, सर्वत्र व्यवस्था न खलु जायमाना वर्तते। यत्र नुमः सकाशात् अनुस्वारः लब्धः वर्तते बृंहणम् इत्यादिषु, तादृशव्यवधाने सत्येव तादृश नुमः सकाशात् लब्धेन अनुस्वारेण व्यवधाने सत्येव नकारस्य णत्वं स्यात्। परन्तु यत्र तु स्वाभाव्येन एव अनुस्वारः वर्तते तृंहणम् इत्यादिषु, तत्र तु अनुस्वारो न स्यात्। कुतः? तत्र स्वाभाव्येन एव अनुस्वारः, क्षन्तव्यः, तत्र तु णत्वं न स्यात् अनुस्वारेण व्यवधाने सति, यतः तत्र तु अनुस्वारः स्वाभाव्येन एव वर्तते, एवं किल। तदेव। एवञ्च नुं ग्रहणं प्रत्याख्येयं, नाम नुं ग्रहणस्य प्रत्याख्यानमेव कर्तव्यम्, एतेन पूर्णतया व्यवस्था न जायमाना वर्तते इत्यत आह। अतः कथयति प्रत्याख्यानं नाम तस्य खण्डनम् अथवा तस्य अनपेक्षायाः प्रकटनं, नापेक्षितम्, एतेन विनापि कार्यं सेत्स्यति। अतः कथयति तच्चेति, मूले पश्यन्तु, तच्चाकर्तुं शक्यम् इति। नाम नुं ग्रहणं यदि सूत्रे न क्रियते चेदपि
व्यवस्था भविष्यति, सर्वत्र व्यवस्था भविष्यति। नाम नुङ्ग्रहणम् अनुसारोपलक्षणार्थमिति यदि उच्यते तच्च अकर्तुं शक्यं। नाम अनुस्वारोपलक्षणार्थं नुङ्ग्रहणं कर्तव्यं। नाम नुमः सकाशात् लभ्यते यः अनुस्वारः तेन व्यवधाने सत्यपि रेफात् षकारात् ऋकारात् च परतः विद्यमानस्य नकारस्य णत्वं भवतु, एतदर्थं नुङ्ग्रहणं कर्तव्यमिति नास्ति इति भावः। समीचीनं। तर्हि कथम् अनुस्वारेण व्यवधाने सति णत्वं स्यात् तदेव अग्रे पृच्छन्नस्ति। पूर्वपक्षम् उपस्थापयति। किं कथयति? ननु नुङ्ग्रहणाभावे तल्लक्षितानुस्वारस्य कथं लाभः इत्यत आह। नाम तर्हि नुङ्ग्रहणं यदि न क्रियते, यदि भवता उच्यते भोः तर्हि तल्लक्षितानुस्वारस्य नाम नुमा लक्ष्यते यः अनुस्वारः, अर्थात् नुमः सकाशात् लभ्यते यः अनुस्वारः नश्चावदान्तस्य झल् इत्यादिभिः प्राप्तः भवति यः, तस्य अनुस्वारस्य कथं लाभः, कथं प्राप्तिः, अर्थात् तेन अनुस्वारेण व्यवधाने सति कथं नकारस्य णत्वस्य प्राप्तिः इत्यर्थः। इत्यत आह। किम् आह? अयोगवाहानामिति। मूले पश्यन्तु। अयोगवाहानाम् अट्सूपदेशस्योक्तत्वात्। नाम अयोगवाहाः ये सन्ति, एवं खलु। तेषाम् अट्सु उपदेशस्य उक्तत्वं, नाम तेषाम् अट्सु उपदेशः उक्तः वर्तते। अनुस्वारः अपि अयोगवाहः अस्ति खलु। सन्धिप्रकरणे च अस्माभिः दृष्टं, नाम अकारोपरि शर्षु च पाठः क्रियते इति उक्तं खलु। अकारोपरि पाठः क्रियते तर्हि अट्सु अपि तस्य अन्तर्भावः अस्ति एव। अट्सु यदि अन्तर्भावः अस्ति तर्हि अट्कुप्वाङ् इति सूत्रे अटि एव तस्य अनुस्वारस्यापि अन्तर्भावः भवति। तर्हि अनुस्वारस्य उपलक्षणार्थम् अयं नुम् तत्र कर्तव्यः इति नास्ति। वा न वा? अयं नुम् तत्र कार्यः इति नास्ति। यतः कथञ्चित् एतेन यः अनुस्वारः लभ्यते तेन अनुस्वारेण व्यवधाने सत्येव तत्र सत्यपि णत्वं भवति इति खलु उच्यते। किमर्थम्? अनुस्वारः तु अटि एव अन्तर्भवति। अतः अनुस्वारः स्वयमेव अट् अस्ति, तर्हि तेन व्यवधाने सत्यपि णत्वं भविष्यत्येव। अतः नापेक्षितं नुम् ग्रहणम्, अयं नुम् अत्र नापेक्षितः इत्युच्यते। एवं खलु। तदेव इदानीम् अयोगवाहशब्दविषये कथयति, विशेषेण तस्य व्युत्पादनं कथयति। किं कथयति पश्यन्तु। न विद्यते योगः येषां वर्णसमाम्नाये, वर्णसमाम्नाय नाम वर्णसमाम्नाय भूताः के भूतानि कानि प्रत्याहारसूत्राणि इत्यर्थः। पश्यन्तु, पुनः पश्यन्तु। न विद्यते योगः येषां वर्णसमाम्नाये ते अयोगाः। समीचीनं। बहुव्रीहि। अनुपदिष्टाः, उपदिष्टैः अगृहीताश्च इत्यर्थः। नाम अनुपदिष्टः, तेषाम् उपदेशः न कृतः वर्तते खलु। उपदिष्टाः सन्ति ये वर्णाः, तैः ते न गृह्यन्ते, तैः अगृहीताः वर्तन्ते एते, अतः अयोगाः। वाहयन्ति प्रयोगं निर्वाहयन्तीति वाहाः। वाहयन्तीति वाहाः। कं वाहयन्ति? प्रयोगं वाहयन्ति अथवा निर्वाहयन्ति। नाम प्रयोगस्य निर्वाहं कुर्वन्ति एते। प्रयोगाः के? अस्माभिः भवद्भिः च ये व्यवह्रियमाणाः वर्तन्ते,
पञ्च पञ्चशः पञ्चदः एतेषाम् अस्माभिः तत्र विभागः दृष्टः खलु सन्धिप्रकरणे अनुस्वारः विसर्गः जिह्वामूलीयम् उपधमानीयं विसर्गश्च एवं खलु तेषु तेषु प्रयोगेषु एतेषाम् उपयोगः भवत्येव खलु वयं प्रतिवाक्यम् एतेषु विद्यमानस्य कस्यचित् प्रयोगं कुर्मः एव वा न वा अतः उच्यते अयोगाश्च ते वाहाश्च अयोगवाहाः अन्ततः कर्मधारयः अत्र उच्यते एवं खलु एवञ्च बहुव्रीहि गर्भकर्मधारयः वर्तते अत्र अयोगाश्च ते वाहाश्च अयोगवाहाः इति अनुस्वारविसर्गादयः ते च अस्माभिः पूर्वं श्रुताः एव पठिताः एव तर्हि अयोगवाहशब्दस्य व्युत्पत्तिः इत्थं भवति अग्रे कथयति अट्सु उपदेशस्य पाठस्य हल्सन्धिनिरूपणावसरे उक्तत्वात् इत्यर्थः एवं खलु नाम अट्सु पाठः अस्य भवति तत्र हल्सन्धिनिरूपणसमये नाम तत्र संस्कर्ता इति उदाहरणनिरूपणसमये अस्माभिः साधितं खलु तत्र अट्सु अपि अस्य पाठो भवति इति एवं किल कथयति स्पष्टं चैतत् हयवरटसूत्रभाष्यवार्तिकयोः अस्माभिः मनसा परिकल्प्य न उच्यते भाष्यकारेण स्वयं हयवरटसूत्रे सिद्धान्तोऽयमुक्तः वर्तते तद्भाष्ये वार्तिके च अयं विषयः उक्तः वर्तते नाम अयोगवाहानाम् अट्सु अन्तर्भावः कार्यः इति एवं खलु कथयति उक्तञ्च अत्रैव सूत्रे भाष्ये अत्र नाम अट्कुवाङ्नुं विवायेऽपि इति सूत्रे भाष्ये उक्तं किं नार्थो नुं ग्रहणेन नाम नुं ग्रहणेन किमपि प्रयोजनमेव नास्ति अर्थः नाम प्रयोजनं यत्किमपि प्रयोजनं नास्ति अनुस्वारे कृते अड्व्यवाये इत्येवात्रणत्वं सिद्धम् इति एवं खलु नाम नुमः अनुस्वारः भवति सत्यम् अङ्गीकुर्मः तस्मिन् अनुस्वारे कृते अड्व्यवाये नाम अट्कुवाङ्नुं व्यवायेपि इति अड्व्यवाये नाम अटि एव तस्य अन्तर्भावः भवति इत्येवत्र णत्वं सिद्धं तेनैव णत्वं सिद्धं खलु किमर्थं प्रकृते नुं ग्रहणं कर्तव्यम् इति समीचीनं तर्हि एतावता किं ज्ञातम् एतावता इदम् अस्माभिः ज्ञातं वर्तते यत् अट्कुवाङ्नुम् इति सूत्रे नुं ग्रहणं नैव कर्तव्यम् नुं ग्रहणम् अकृत्वापि तृङ्हणं बृङ्हणम् इत्यादिषु निश्चयेन णत्वं भविष्यत्येव सम्यक् आम् पूर्वं या पङ्क्तिः तद् प्रेण्वन इति विषये या पङ्क्तिः तत्र णत्वप्राप्तिप्रकारं यथा दर्शयति तत्र तु संशयः इतोपि स्थितः एव वर्तते कुमती च इति तु सूत्रां न भवति प्रातिपदिकान्तनुं विभक्तिषु इत्यपि नैव बुध्यते भवतु तथापि गच्छता कालेन कदाचित् अस्माकमेव अवगमने तत्र न्यूनता अस्ति इति कदाचित् स्पष्टता स्यात् इत्येव उक्त्वा अग्रे प्रविश्यते एवञ्च तर्हि अयोगवाहानाम् अट्सूपदेशत्वात् अनुसारस्य अटीव अन्तर्भावः भवति नुं ग्रहणं न कर्तव्यम् इति प्रतिपादितं परन्तु तदिदं सर्वं सिद्धान्तम् अवगत्य अस्माभिः सूत्रम् अट्कुप्वाङ् व्यवायेऽपि एवं पठनीयम् इति नास्ति ऋषिणा यथा सूत्रं पठितं तथैव पठनीयम् अट्कुवाङ् नुं व्यवायेऽपि नुं सहितमेव सूत्रं पठनीयम् तेन तु अस्मदादिभ्यः चिन्तनाय कश्चन अवसरः प्रदत्तः यद्भोः चिन्तयन्तु
नुं ग्रहणमपेक्षितं वा न वा अथवा प्रकारान्तरेणापि सिद्ध्यति वा न वा इत्यादि। प्रत्याख्यानशैली च अस्माकं बुद्धिकौशलवर्धनाय एव कश्चन माध्यमविशेषः भवति। समर्थनशैली प्रत्याख्यानशैली च बहूनि सूत्राणि अथवा सूत्रेषु विद्यमानः सः भागः सः एकदेशः वा भाष्यकारैः प्रत्याख्यातानि वर्तन्ते अथवा सः भागः प्रत्याख्यातः वर्तते। तत्सर्वम् अस्माकमेव तत्र बुद्धिकौशलवर्धनाय इत्येव पूर्वपक्षोपस्थापनपूर्वकं तत्र अस्माकमेव तत्र विकासाय भवति। समीचीनम्। अग्रे कथयति व्याख्याता इति णत्व इति मूले पश्यन्तु। इति णत्वे प्राप्ते इति यतोहि अस्माकं प्रसङ्गः क्व प्रवर्तते, अस्माकं प्रसङ्गस्तु अन्यत्र वर्तते खलु। अस्माभिः तु रामशब्दस्य तत्र द्वितीयाविभक्तेः बहुवचनस्य रूपं निर्मितं वर्तते, रामान्। तत्र णत्वप्राप्तिः शङ्किता वर्तते। एतावता अट्कुवाङ्मं व्यवायपिति सूत्रं यावत् पठितं यावत् ज्ञातम् अस्ति तस्य च यः अर्थः अस्माभिः अवगतः वर्तते तदनुसारं रामान् इत्यत्र नकारस्य णत्वेन भाव्यं खलु। तदेव इति णत्वे प्राप्ते, परन्तु तत्र णत्वं नापेक्षितम्। अतः एव णत्वे प्राप्ते इत्येव उच्यते, न तु णत्वे कृते इति न। णत्वे प्राप्ते कुतः, प्राप्तिरेव कुतः उच्यते, यतः तस्य निषेधः उच्यते। तदेव व्याख्याता अग्रे कथयति। शसवयवस्य नाम शसः अवयवस्य नकारस्य णकारे प्राप्ते इत्यर्थः। तस्य यः नकारः वर्तते तस्य णत्वं प्राप्तं भवति, परन्तु तस्य णत्वं तु नापेक्षितम्। अन्यथा रामान् इति अनिष्टः प्रयोगः लब्धो भविष्यति। प्रयोगस्तु कः अपेक्षितः, रामान् इत्येव प्रयोगः अपेक्षितः। एवं खलु। ततः उच्यते सूत्रमग्रे, नाम निषेधः उच्यते। किं सूत्रं वर्तते, पदान्तस्य इति अस्ति। सम्यक्। तत्र सूत्रे एकमेव पदं वर्तते, षष्ठीविभक्तेः एकवचनं भवति। कथयति व्याख्याता, रसाभ्यां नोणः इत्यनुवर्तते, नाम रसाभ्यां नोणः समानपदे इति अनुवर्तते। ततः कथयति नभाभूपू, तत्र णत्वेषु एव णत्वप्रकरणे एव एकं सूत्रं, नभाभूपू कमिगमिप्यायि वेपाम्, तस्मात् सूत्रात् न इति अनुवर्तते। कथयति इत्यतः च इत्यतः नेति च इति। तदाह पदान्तस्य नस्य इत्यादिना, नाम एतावत् अनुवर्तनादिकं विधाय एवं खलु सूत्रार्थः उच्यते। मूले पश्यन्तु, पदान्तस्य नस्य णत्वं न स्यात्, सिद्धं तावदेव। पदं जानीमः, पदस्य अन्तं जानीमः, एवं खलु। तर्हि पदान्ते विद्यमानः यः नकारः तस्य नकारस्य णत्वं न भवति। वयं पश्यामः अस्माकं सविधे तत्र रामान् इति पदस्य अन्ते नकारः वर्तते, अतः तस्य अट्कुवाङ्मं व्यवायेपि इत्यनेन सूत्रेण यः यद् णत्वं प्राप्तं तस्य णत्वस्य निषेधः उच्यते। अतः
रामान् इत्येव प्रयोगः भवति, न तु रामान् इति प्रयोगः भवति। तर्हि ऐषोतारः णत्वप्रपञ्चस्य कश्चनैव विचारः, किञ्चिदेव विचारः अत्र अस्माभिः कृतः। परन्तु अट्कुवाङ्मम् इत्यस्य अपेक्षा रामशब्दस्य सिद्धौ, नाम रामशब्दस्य अन्येषामपि रूपाणां सिद्ध्यर्थं वर्तते। अतः सूक्ष्मेक्षिकया भवद्भिः श्रुतम् अवगतं च इति कृत्वा अग्रे इदं सर्वमपि तत्र प्रयोजनाय भविष्यति। समीचीनम् इति एतत् सूत्रगतः विशेषः अट्कुवाङ्मं व्यवायेऽपि इत्यत्र पदान्तस्य इत्यत्र च। इदानीम् अस्माभिः विभक्तिद्वयं तु समापितं। विभक्तिद्वयस्य व्यवस्था दृष्टा अकारान्तशब्दानां। प्रथमा विभक्तिः, द्वितीया च विभक्तिः दृष्टा। तदधुना तृतीयायां विभक्तौ प्रवेशः भवति। तत्र अग्रिमं सूत्रं पठनीयं वर्तते, परन्तु तस्य सूत्रस्य अवतरणिकायां केचन विषयाः व्याख्यात्राः सन्ति उच्यमानाः। ते विषयाः अस्माभिः द्रष्टव्याः। किं कथयति इति चेत् पश्यन्तु, तत्र टा इति टकार आदौ कथयति, अथ तृतीया विभक्तिः। सम्यक्, तृतीया विभक्तिः अर्थात् टाभ्यां भिस् इति प्रत्ययत्रय समवायस्य तृतीया विभक्तिः इति नाम भवति, अथवा तत्र विद्यमानस्य ऐकिकस्यापि तृतीया विभक्तिः इति नाम भवितुमर्हति। वचनशः विभागः क्रियते। तृतीया विभक्तेः एकवचनं, तृतीया विभक्तेः द्विवचनं, बहुवचनं च। एवं खलु। तत्र कथयति, तत्र टा इति टकारस्य चुटु इति इतुसंज्ञायां लोपः। एवं खलु। रामशब्दात् टा प्रत्ययः भवति। राम टा, चुटु इत्यनेन इतुसंज्ञा भवति, लोपो भवति। किमवशिष्यते? राम आ। कथयति, टकारोच्चारणं तु टाङ्सिंहसाम्मिनात्स्याः इति एकं सूत्रम् अग्रे पठिष्यते। टकारोच्चारणं तु टाङ्सिंहसां द्वितीयाटौ स्वेनः इति एकं सूत्रम् अग्रे पठिष्यते अस्माभिः। कथयति, द्वितीयाटौ सु इत्यादौ विशेषणार्थम् इति। नाम तेषु सूत्रेषु तत्र टाङ्सिंहसा नाम टा इत्यनेन तृतीयविभक्तेः एकवचनत्वं तत्र अवगन्तव्यम्। अन्यथा आङ्सिंहसामिनात्स्याः इत्यनेन कस्यापि आ इत्यस्य ग्रहणं स्यात्। तत्र द्वितीयाटौ स्वेनः, टौ सु, तत्रापि टा इति पठितं। यदि द्वितीया औ स्वेन तर्हि तु द्वितीया स्वेनः इति सूत्रिते सति आ इत्यस्य स्थाने अपि तत् सूत्रेण उक्ता या व्यवस्था, सा व्यवस्था अनिष्टा प्राप्ता स्यात् इतरत्रापि। अतः विशेषेण तत्र तृतीया विभक्तेः एकवचनस्य एव ग्रहणं भवतु टा इति उच्चारिते सति, अन्यस्य सामान्यस्य आ इत्यस्य ग्रहणं न भवतु इति एतदर्थमत्र टकारोच्चारणं विशेषेण सूत्रकारेण कृतं वर्तते। समीचीनम् इत्युक्तं। तत्र एतेषु स्थलेषु विशेषणार्थम् इदं भवति। सम्यक्, तच्च अनुपदमेव अग्रे अग्रे स्फुटीभविष्यति। कथयति, राम इति स्थिते अङ्गकार्यं विधास्यन् अङ्गसंज्ञामाह इति। एवं खलु। नाम अङ्गकार्यम् अग्रे कर्तव्यं वर्तते। तदर्थम् अङ्गसंज्ञा नाम किं नाम अङ्गं? वयं प्रायः ग्रन्थस्य आरम्भादेव तत्र विचारेषु अङ्गम् इति शृण्वन्तः आगताः स्मः एतावता। अङ्गं किं भवति तद् इदानीम् अग्रे
यत् सूत्रम् अस्माभिः पठिष्यते तेन ज्ञास्यते। समीचीनं। तच्च सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य तत्र 16 पाठः सम्पन्नतां गतः।